मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अच्सन्धिप्रकरणे भवामः। तस्य प्रकरणस्य पञ्चमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तत्र स्थानिवदादेशो नल्विधौ इति सूत्रे अनल्विधौ इति यः निषेधः उक्तः तत्र न अल्विधिः अल्विधिः तस्मिन् अल्विधौ अनल्विधौ इति यः विग्रहः प्रदर्श्यते, नाम अल्विधौ स्थानिवद्भावः न भवति। तर्हि अल्विधौ नाम अल्विधिः नाम कः? तत्र अल्विधिः नाम अलाविधिः अल्विधिः, अलहविधिः अल्विधिः, अलहविधिः अल्विधिः, अलिविधिः अलिविधिः इति चतुर्धा यः विग्रहः प्रदर्श्यते तत्र चतुर्षु अपि विग्रहेषु प्रथमविग्रहत्रयं यद्भवति तस्य विग्रहत्रयस्य तत्र क्रमशः उदाहरणानि दृष्टानि। तत्र तृतीयान्ततया विग्रहः दर्शितः अलाविधिः अल्विधिः तस्मिन् अल्विधौ स्थानिवद्भावः न भवति। तत्र स्थानिवद्भावः यः प्राप्तः तस्य निषेधस्य उदाहरणं तु व्यूढोरस्केन इति दृष्टं। तत्र सकारः यः भवति सः विसर्गधर्मं न प्राप्नोति। विसर्गधर्मं न प्राप्नोति तर्हि तस्य अच्त्वम् अपि न भवति। अच्त्वं यदि न भवति तर्हि तत्र अच्त्वमादाय अट्कुपाङ्गं व्यवायेपि इत्यनेन प्राप्यमाणं णत्वमपि न भवति। कुतः? सकारव्यवधानेन। अतः व्यूढोरस्केण इति रूपं न भवति, अपि तु व्यूढोरस्केन इत्येव रूपं भवति इति तत्र अल्विधौ स्थानिवद्भावस्य निषेधस्य प्रयोजनं दृष्टं। तदनन्तरम् अस्माभिः अलहपरस्य विधिः अल्विधिः भवति इति द्वितीयः विग्रहः गृहीतः। तस्मिन् अल्विधौ स्थानिवद्भावस्य निषेधस्य प्रयोजनं तु दृष्टं द्यौहौ इति। तत्र दिव इति शब्दात् सुप्रत्यये परतः स इत्यस्य वर्णस्य स्थाने दिव औत् इत्यनेन सूत्रेण औदादेशः क्रियते। नाम औ इति आदेशः क्रियते। दि औ इत्यवस्थायां यणि सति तत्र द्यौहौ इति रूपं सिद्ध्यति। परन्तु तत्र यदि नाम अलहपरस्य विधौ कर्तव्ये यदि आदेशः स्थानिवत् स्यात्, नाम औ इति स्थानिवत् स्यात्, नाम व इति वत् स्यात्, तर्हि औकारे अपि व्यञ्जनत्वं प्रविष्टं स्यात्, अर्थात् हल्त्वं प्रविष्टं स्यात्। हल्त्वस्य प्रवेशद्वारा तु तत्र द्यौ इत्यस्मात् परतः यः सुप्रत्ययः तस्य लोप एव स्यात्। तस्य लोपः यदि स्यात् तर्हि तत्र द्यौहौ इति रूपं न स्यात्, द्यौ इत्येव रूपं स्यात्। द्यौ इति तु अनिष्टः प्रयोगः। अतः तत्र अलः परस्य विधौ कर्तव्ये तत्र आदेशः स्थानिवत् न भवति इति अल्विधौ स्थानिवद्भावस्य अन्यः कश्चन तत्र प्रयोगः अथवा अन्यत् एकम् उदाहरणम् अस्माभिः दृष्टम् अलः परस्य विधौ इति विग्रहपक्षे। तदनन्तरम् अस्माभिः तत्र षष्ठ्यन्ततया विग्रहः आश्रितः। अलहविधिः अल्विधिः तस्मिन् अल्विधौ स्थानिवद्भावः न भवति इति यत् सूत्रस्य द्वितीयेन वाक्येन उच्यते तस्य उदाहरणं दृष्टं द्युकामः इति। तत्र विग्रहः दृष्टः दिविकामः यस्य सः द्युकामः। अत्र दिवकामः इत्यवस्थायां दिव इत्यस्य वकारस्य स्थाने दिव उत् इत्यनेन सूत्रेण उदादेशः क्रियते। दि उ काम इत्यवस्थायां यणि सति द्युकामः इति रूपं सिद्ध्यति। वकारस्य उकारानन्तरं यणि सति द्युकामः इति रूपं सिद्ध्यति। तत्र यदि वकारः आदेशः क्षन्तव्यः उकारः इति आदेशः स्थानिनः वकारस्य धर्मं यदि लभेत तर्हि सः उ इति तत्र वत्वं भजेत। वत्वं यदि तस्य स्यात् तर्हि तादृशस्य वकारस्य तत्र लोप एव स्यात्।
कुतः नाम तादृशवत्वापन्नस्य उकारस्य लोप एव स्यात् कुतः लोपो व्योर्वलि इत्यस्य प्रवृत्त्या अतः तन्मा भूत् इति एतदर्थं तत्र उच्यते यत् अल्विधौ स्थानिवद्भावः न स्यात् अनल्विधौ इति निषेधात् अतः तत्र अलः विधौ सत्यपि तत्र स्थानिवद्भावः नापेक्षितः इति कृत्वा तत्र अनल्विधौ इत्यस्य निषेधस्य प्रयोजनम् इदम् अपि अस्माभिः एकं दृष्टं समीचीनम् एतावान् विषयः अस्माभिः गतपाठे पञ्चमे पाठे पठितः अधुना तावत् वयं चतुर्थं विग्रहम् आश्रित्य स्थानिवद्भावस्य सम्प्राप्तेः निषेधं वयं कथयिष्यामः चतुर्थः विग्रहः तत्र विहितः अलिविधिः अल्विधिः इति अतः तत्र उच्यते अलिविधौ यथा इतः अग्रे षष्ठः पाठः आरब्धः भवति अच्सन्धिप्रकरणस्य अतः तत्र अवधानं कुर्वन्तु अलिविधौ यथा इत्यतः अग्रे आरब्धव्यं वर्तते व्याख्यायां पश्यन्तु उदाहरणं दीयते क इष्टः इति आदौ क इष्टः इति रूपमेव साधयामः तदनन्तरं सिद्धान्ते प्रविशामः कथयति यजेः क्तः इति नाम यज इति धातुः यः वर्तते अत्र पूजादिषु अर्थेषु तस्मात् धातोः क्तप्रत्ययः क्रियते एवं किल का स्थितिः लभ्यते यज ता क्तस्य किम् अवशिष्यते ता इत्येव अवशिष्यते यज ता इत्यवस्थायां तत्र यज इति धातुः यः तस्मिन् यः यकारः वर्तते खलु तस्य यकारस्य वचिसोऽपि यजादिनाङ्किति इत्यनेन सूत्रेण सम्प्रसारणं भवति सम्प्रसारणस्य सामान्यः परिचयः अस्माकं वर्तते एव यतः पूर्वं बहुत्र चर्चा जाता वर्तते इग्यणः सम्प्रसारणं नाम यणः इक् इति सम्प्रसारणं भवति यजधातौ यणकः य तस्य स्थाने इक् इति सम्प्रसारणं भवति नाम इक् इति सम्प्रसारणात् तत्र कः उपस्थितः भवति इकारः उपस्थितः भवति तर्हि का स्थितिः जायते इ अ ज ता सम्प्रसारणाच्च इत्यनेन इ अ अनयोः पूर्वरूपम् इति एकादेशः भवति पूर्वरूप एकादेशः भवति अर्थात् इकारस्य अकारस्य च स्थाने इकारः एव भवति का स्थितिः जायते इज त इत्यवस्थायां तत्र जकारस्य स्थाने षकारः भवति केन सूत्रेण व्रश्च भ्रश्च सृज मृज यज राज भ्राजच्छशांक्षः का स्थितिः जायते इष त इत्यवस्थायां ष्टुनाष्टुः इत्यनेन सूत्रेण तकारस्य स्थाने नाम क्तप्रत्ययस्य यः तकारः वर्तते तस्य स्थाने टकारः भवति अतः इष ट इति तत्र मेलनेन इष्ट इति रूपं सिद्धं भवति ततः सु सस्यरुत्ते विसर्गे सति इष्टः इति प्रयोगः सिद्धः भवति समीचीनम् इति एकं रूपं सिद्धम् इष्टः परन्तु अस्माकं विचारः कुत्र वर्तते क इष्टः इत्यत्र वर्तते समीचीनम् अतः क इष्टः इति सम्मिलितं रूपमपि साधयामः अधुना तत्र इष्टः इति तु अस्माभिः साधितम् इष्टः इति कथं सिद्धं तद् अस्माकं बुद्धौ अस्ति अधुना तत्र क इष्टः इत्यत्र अवधानं कुर्वन्तु अवश्यम् आदेशः कः स्थानीकः तत्र यणः इक् इति आदेशः वर्तते सम्प्रसारणरूपः इको यणचि इत्यस्य साक्षात् वैपरीत्यं भवति सम्प्रसारणे
अत्र यणः इक् इति सम्प्रसारणं वर्तते। नाम यज इत्यत्र यः य तस्य इ इति आदेशः यः सम्प्रसारणाख्यः आदेशः यः नाम सम्प्रसारणवर्णः यः तस्य स्थाने जातः सः आदेशः भवति इति अस्माभिः बुद्धौ स्थापनीयं। समीचीनं। ततः अत्र क इष्टः इति साधनीयम्। इष्टः परतः वर्तते, नाम इष्टः इति पदं परतः वर्तते। ततः पूर्वं क इति कथम् आगतं तत्रापि काचित् प्रक्रिया अस्माभिः अवगन्तव्या। किम् इति शब्दः, तस्मात् सुप्रत्ययः। किं सु, किम् इत्यस्य स्थाने एकं सूत्रम् अग्रे पठिष्यते अस्माभिः तद्धितेषु। क इति आदेशः भवति। किमः कः तद्धितेषु वा शब्दाधिकारे प्रायशः पठिष्यते। अस्तु, किमः कः नाम किं स्थाने क इति आदेशः भवति। किं लभ्यते क, ततः कः प्रत्ययः सुप्रत्ययः कृतः वर्तते खलु। क सु इष्टः इति स्थितिः भवति। क सु इष्टः, इष्टः इति पदं परतः तथैव स्वीकुर्वन्तु। क सु इष्टः इत्यवस्थायां सु इत्यस्य उकारः यः तस्य इत्संज्ञा भवति। इत्संज्ञत्वात् लोपः भवति। किम् अवशिष्यते कस् इष्टः। कस् इष्टः इत्यवस्थायां कस् इत्यत्र यः सकारः, यः सुप्रत्ययस्य सकारः लब्धः, तस्य स्थाने रुत्वं केन ससजुषो रुः इत्यनेन किं लब्धं करु इष्टः। रुत्वस्य तत्र एकं सूत्रं वर्तते। रुस्थाने उत्वं क्षन्तव्यः, रुस्थाने यत्वं करोति, यकारं करोति। केन सूत्रेण भो भगो अघो अपूर्वस्य योषि। तस्य कः अर्थः भवति। रु इत्यस्य य इति, य नाम व्यञ्जनं, य इति व्यञ्जनं, व्यञ्जनादेशः नाम यादेशः भवति। नाम रुस्थाने यत्वं भवति कदा, यदा अश्वर्णः परतः भवति। पूर्वं च तस्मात् अकारः अपेक्षितः। अत्र वयं पश्यन्तः स्मः क रु इष्टः इत्यवस्थायां रु इत्यस्मात् पूर्वम् अकारः अस्ति एव, ककारोत्तरवर्ती अकारः अस्ति एव। परतः अश्वर्णः अपि अस्ति। सः अश्वर्णः कः, इष्टः इत्यस्य इकारः अश् प्रत्याहारे अन्तर्भवति इति कृत्वा सः परतः अशं लभते। कः भो भगो अघो अपूर्वस्य योषि इति सूत्रम्। समीचीनम्। अतः अत्र भो भगो अघो अपूर्वस्य इत्यनेन इत्यस्य सूत्रस्य कृते यद्यदपेक्षितं तत्तत्सर्वम् अस्ति। रु इत्यस्मात् पूर्वम् अकारः अपि अस्ति, परतः अश् अपि अस्ति, अतः रु स्थाने यकारं करोति। का स्थितिः जायते क य इष्टः, कय् इष्टः इति स्थितिः जाता। क य इष्टः इत्यवस्थायाम् एकं सूत्रं लोपः शाकल्यस्य। तेन अत्र अस्य यकारस्य लोपः क्रियते। तस्य कः अर्थः, पदान्तयोः यवयोः लोपः भवति अशिपरतः, तस्य कृते अपि अश्परकत्वम् अपेक्षितम्। अपि च यकारात् पूर्वम् अकारः अपि अपेक्षितः। नाम निमित्तानि समानानि एव सन्ति प्रायशः तस्य। यानि निमित्तानि भो भगो अघो अपूर्वस्य योषि इति यत्त्वविधायकस्य सूत्रस्य वर्तन्ते। तस्य कृतेपि परतः अश् अपेक्षितः, अस्य कृतेपि परतः अश् अपेक्षितः। अतः लोपशाकल्यस्य इत्यनेन अत्र यकारस्य लोपः क्रियते। किम् अवशिष्यते क इष्टः। क इष्टः इति रूपं भवति। क इष्टः एतदनन्तरं गुणः तु न भवति, तद्भवन्तः जानन्ति एव, पूर्वत्र सिद्धं। यतः यः अत्र शाकल्यलोपः वर्तते सः असिद्धः वर्तते। कस्य दृष्टौ,
सपादसप्ताध्याय्यां विद्यमानस्य आदुगुणः इत्यस्य दृष्टौ। आदुगुणः इति यलोपं न पश्यति, सः यकारव्यवधानमेव पश्यति, अतः गुणस्तु न भवति, अतः क इष्टः इति एव तत्र प्रयोगः भवति। समीचीनं। रूपसिद्धिः ज्ञाता अस्माभिः। इष्टः, अत्र उभयोः अपि रूपयोः सिद्धिः अपेक्षिता। कः इत्यस्यापि रूपसिद्धिः अपेक्षिता, रूपसिद्धेः सामान्यं ज्ञानम् अपेक्षितं, यः क्रमेण या रूपसिद्धिः अस्माभिः कृता तस्य अत्र अस्माकं ज्ञानमपेक्षितम्। इष्टः इत्यस्यापि अस्माकं रूपसिद्धेः ज्ञानम् अत्र अपेक्षितं। समीचीनम्। अतः अत्र कः इष्टः इत्यत्र क इष्टः इत्यत्र क इष्टः इत्यपि एकः प्रयोगः वर्तते, यतः सन्धिकार्यम् अत्र द्वयोः पदयोः योगदानेन जातं वर्तते। सन्धिकार्यं नाम तदेव यलोपः। यलोपं यावत् सन्धिकार्यम् अत्र कृतं तद् अनयोः उभयोः अपि योगदानेन एव सम्पन्नं वर्तते। अतः अस्माकं यः विचारः अधुना अत्र वर्तते सः विचारः क इष्टः इति पदद्वयमादाय अपि भविष्यति। पदद्वयमादाय एव अस्माकं विचारः अत्र प्रवर्त्स्यति। अस्माकं विचारः अस्ति अलिविधिः स्थानिवद्भावः न भवति। अत्र अलि इति सप्तम्यन्ततया विग्रहः यः कृतः तस्य प्रयोजनं तु अचिरेण ज्ञास्यते। अस्तु, इतः परं वयं सिद्धान्ते इदानीं प्रविशन्तः स्मः। एतावता तत्र यावान् विचारः प्रवृत्तः तस्य विचारस्य स्पष्टीकरणं बुद्धौ भवतां भवतु। नाम प्रक्रिया या दृष्टा अत्र क इष्टः एतावत् उभयोः रूपयोः नाम प्रक्रिया अथवा सन्धिकार्यं यावती प्रक्रिया अस्माभिः दृष्टा चर्चिता सा भवतां बुद्धौ भवतु, अथवा पुरतः टिप्पणीपुस्तिकायां भवन्तः एतावता तल्लिखितवन्तः स्युः इति अहं भावयामि। अस्तु, इदानीं पङ्क्तिं पश्यन्तु अग्रे किं कथयति। अत्र नाम कुत्र? क इष्टः इत्यत्र यकारस्थानिकसम्प्रसारणस्य इकारस्य स्थानिवद्भावेन हस्त्वात् हसि च इत्युत्वं प्राप्तं न भवति। पश्यन्तु, इष्टः इति क इष्टः इत्यत्र इष्टः इति प्रयोगः साधितः किल? तत्र आदेशः कः? इकारः। स्थानीकः यकारः। कुतः? यतः यस् इत्यस्य स्थाने खलु इ इति आदेशः कृतः। तर्हि आदेशः अर्थात् इकारः स्थानिवत् स्यात्, अर्थात् यवत् स्यात्। नाम स्थानिवदादेशो नल्विधौ इत्यस्य स्थानिवदादेशः नाम आदेशः स्थानिवत् स्यात् इति एतावता वाक्येन अत्र स्थानिवद्भावस्य प्राप्तिः अस्ति। प्राप्तिः यदि अस्ति तर्हि एषः इ इति यः वर्तते सः इदानीं यवत् स्यात्। य इति यद् व्यञ्जनं वर्तते सः हश् प्रत्याहारे अन्तर्भवति। एवं वा न वा? य इत्यस्य व्यञ्जनस्य हश् प्रत्याहारे अन्तर्भावः जायते स्थानिवद्भावेन। कुतः? यतः इ इदानीं हश् सम्पन्नः। कुतः सम्पन्नः? यतः इ मध्ये इ इदानीं स्थानिवद्भावेन यकारधर्मं लभते। यकारधर्मः कः? यकारधर्मः हश् धर्मः अपि अस्ति। कुतः? यतः यवर्णः हसि अपि अन्तर्भवति इत्यतः। यवर्णः हसि अपि अन्तर्भवति इति कृत्वा एषः इदानीम् इकारः यः आदेशः सः हश् धर्मं प्राप्नोति। हश् धर्मं यदि प्राप्नोति तर्हि करु इष्टः इत्यवस्थायाम् अत्र रोः स्थाने यत्वं न स्यात्। केन? भो भगो अघो अपूर्वस्य योषि इत्यनेन।
कुतः? यथा अग्रे कः वर्तते? अग्रे तु वर्तते हश्। द्रष्टुम् इकारः अस्ति, परन्तु स्थानिवद्भावेन इदानीं तस्मिन् य-धर्मः प्रविष्टः। य च हसि अन्तर्भवति इति कृत्वा इदानीम् अग्रे अश् नास्ति, हश् अस्ति। हसि इकारः नान्तर्भवति, हसि यकारः एव अन्तर्भवति। हश् अस्ति इति कृत्वा हसि च इत्यनेन सूत्रेण रु इत्यस्य स्थाने उकारः स्यात्। कः स्यात्? उकारः स्यात्। अतः कथम् उकारः स्यात्? हसि परतः हश् कश्चन अल्, अतः तस्मिन् अलि परतः अलिविधिः अल्विधिः इति खलु अस्माभिः विगृह्यमाणं वर्तते। अतः तत्रापि सम्बन्धः स्थापनीयः। अतः हश् रूपे अलि परतः अथवा हसि परतः। अत्र रु स्थाने उ स्यात्। रु स्थाने उ यदि स्यात् तर्हि का स्थितिः स्यात्? क उ इष्टः। तदनन्तरं गुणः स्यात्। को नाम क उ अनयोः गुणः स्यात्। को इष्टः। समीचीनं। को इष्टः इति अनिष्टः प्रयोगः स्यात्। को इष्टः इति प्रयोगः तु नापेक्षितः। अतः किं कर्तव्यम्? अतः तत्र अलिविधौ कर्तव्ये स्थानिवद्भावः न भवति इति वक्तव्यम्। तच्च अनल्विधौ इति सूत्रस्थ निषेधद्वारा उच्यते। तत्रापि अलिविधिः अल्विधिः तस्मिन् विधौ कर्तव्ये स्थानिवद्भावः न भवति इति विग्रहे आश्रिते तादृशः अर्थः अस्माकं सविधे भवति उपलब्धः। अतः अलि परतः तत्र यः विधिः प्राप्यमाणः वर्तते सः विधिः न प्राप्तः भवतु। एतदर्थम् अल्विधौ अत्र स्थानिवद्भावस्य निषेधः उच्यते। स्थानिवद्भावस्य निषेधः यदि उक्तः तर्हि इष्टः इत्यस्य इकारः यकारधर्मं न लभते। यकारधर्मं यदि न लभते तर्हि तत्र इकारस्य हस्त्वमपि न भवति। इकारस्य हस्त्वं यदि न भवति तर्हि करु इष्टः इत्यवस्थायां हसि च इत्यस्यापि प्रवृत्तिः न भवति। भोवगो अघो अपूर्वस्य योषि इत्यस्य एव तत्र अवसरः भवति। तेन तत्र यत्त्वं विधीयते। यत्त्वानन्तरं लोपशाकल्यस्य इत्यनेन विकल्पेन यलोपः विधीयते। पक्षे विसर्गः अपि भवति। तद्वयम् अग्रे ज्ञास्यामः। कः इष्टः इत्यपि साधुप्रयोगः, क इष्टः इत्यपि प्रयोगः साधुरेव। अतः अल्विधौ स्थानिवद्भावस्य निषेधस्य प्रयोजनम् इदं भवति। समीचीनम्। तत्र अल्विधिः यत्र न भवति तत्र तु स्थानिवद्भावः भवत्येव। तस्य तु उदाहरणं मया पूर्वम् उक्तमेव रामैः। तत्र ऐसादेशे सुपः धर्मः, सुप्कः तत्र भिस् रूपस्य सुपः धर्मः अपेक्षितः येन सुबन्तत्वं रामैः इत्यस्य भवतु इति स्थानिवद्भावस्य चारितार्थ्यं तत्र वर्तते। परन्तु सामान्येन स्थानिवद्भावः यथा विहितः सः अल्विधौ अपि प्राप्यमाणः आसीत् इति कृत्वा अल्विधौ तस्य निषेधः उच्यते। न अल्विधौ। भोः, आदेशः स्थानिवत् अल्विधौ न भवतु, अन्यत्र सर्वत्रापि भवतु नाम चिन्ता नास्ति। एवञ्च अल्विधिः इत्यस्य चतुर्धा अस्माभिः ये विग्रहाः दृष्टाः तेषां विग्रहाणां पृथक् पृथक् उदाहरणानि दृष्टानि। पृथक् पृथक् उदाहरणेषु स्थानिवद्भावस्य प्राप्तिः दृष्टा, तस्य च निवृत्तिः दृष्टा। सर्वत्र च अस्माभिः दृश्यमानमस्ति येषु चतुर्षु अपि स्थानेषु यत् अल्विधिः वर्तते। नाम एकम् अलम् आश्रित्य क्वचित् अलाविधिः वर्तते, क्वचित् अलः परस्य विधिः वर्तते, क्वचित् अलः स्थाने विधिः वर्तते, क्वचित् अलिपरतः विधिः तत्र प्राप्यमाणः भवति। तादृश अल्विधौ कर्तव्ये
स्थानिवद्भावः न भवति इति अस्माभिः तत्र विषयः दृष्टः। समीचीनम्। एतेन एतावता कृतेन विचारेण अहं भावयामि, विश्वसिमि च यत् स्थानिवदादेशो नर्विधौ इति सूत्रस्य काचित् कल्पना, काचित् स्पष्टता भवतां बुद्धौ एतावता आगता स्यात् इति अहं भावयामि। तथापि यदि कश्चन संशयः भवतां बुद्धौ स्थितः स्यात् एतावता, तस्य गच्छता कालेन अग्रिमे ये विचाराः अस्माभिः करिष्यन्ते अग्रे, तेषां विचाराणाम् इतोपि श्रवणेन तेषां स्पष्टता भवतां भविष्यति। तथापि यदि कश्चन संशयः अथवा मया एव अन्यथा क्वचित् प्रतिपादनं कृतं यदि स्यात् एतावता, तर्हि तत्र भवन्तः वैयक्तिकरूपेणापि मां पृष्ट्वा तस्याः शङ्कायाः अथवा मया अन्यथा कृतस्य प्रतिपादनस्य परिहारार्थं भवन्तः वक्तुं शक्नुवन्ति। यावत् शक्यं तु मूलानुरूपं व्याख्यानुरूपमेव प्रतिपादनं भवतु इत्येव मम प्रयासः भवति। तथापि कदाचित् क्वचित् मम अज्ञानवशात् अथवा अनवधानवशात् अन्यथा यदि उक्तं भवति, तर्हि निश्चयेन भवद्भिः अहं तत्र जागरूको कर्तव्यः इति प्रार्थये। यतः गभीरः एषः विषयः भवति, स्थानिवद्भावविषयः, अपि च अपेक्षितः च अस्ति। यदि अग्रे व्याकरणस्य विविधानां सोपानानाम् अस्माभिः अवगमनं कर्तव्यं, तेषाम् आरोहणं यदि कर्तव्यं, तर्हि अस्तु। अग्रे सन्ति इतोपि विचाराः, तेऽपि श्रोतव्याः। आम्, मूलस्य तु मया स्पष्टता भवताम् आरम्भे एव कृता वर्तते। तस्य च मूलस्य भवताम् इतोपि इदानीं स्पष्टता जायमाना स्यात् इति अहं भावयामि। वयं स्मः क्व सुधी उपास्यः इत्यत्र ई स्थाने य विहितः। तत्र स्थानिवद्भावेन ई धर्मः प्राप्तः कस्मिन्? यकारे। अतः अच्त्वं तस्य यकारस्यापि अधुना वर्तते। तथा चेत् अनचिच इत्यस्य अत्र प्रवृत्तिः एव न स्यात्। कुतः? यरः परः अच् लभ्यमानः वर्तते स्थानिवद्भावेन, अच्नापेक्षितः। अतः एव तत्र उच्यते न अल्विधौ, तत्रापि अल्विधिः वर्तते। इकः स्थाने य विहितः वर्तते, अतः अल्विधौ स्थानिवद्भावो न भवति इति कृत्वा प्राप्तः स्थानिवद्भावः तत्र वार्यते। तस्य वारणानन्तरं तत्र किं भवति? द्वित्वं तत्र प्रवृत्तं भवति। अतः सुधध य उपास्य इति सिद्धं भवति। परन्तु तां चर्चां प्रति आगन्तुम् इदानीम् इतोपि व्याख्यागताः विचाराः अस्माभिः सन्ति श्रोतव्याः। अग्रे कः विषयः उच्यते तद् श्रोतव्यः। किं कथयति? अग्रिमां पङ्क्तिं पश्यामः। अल्चेह नाम अल्च इह, इह नाम अत्र, स्थानीभूतः स्थान्यवयवश्च गृह्यते। अवधानेन श्रोतव्यम्। अत्र अग्रे महतः रहस्यस्य अनावरणं भविष्यति, काचित् स्पष्टता अपि भविष्यति, अग्रिमाणां विचाराणां पृष्ठभूमिः च निर्मिता भविष्यति। नाम अस्माभिः अल्विधिः इत्यस्य चतुर्धा विग्रहः कृतः खलु। तेन व्याजेन अल्विधिः नाम कः इत्यपि स्पष्टता जाता अस्माकं। तेन व्याजेन च अल् नाम कः इत्यपि स्पष्टता जाता। तत्र अल् इत्यनेन किं ग्राह्यम् इति इतोपि स्पष्टतां कुर्वन् कथयति अग्रे व्याख्याता। नाम अल् च अत्र नाम अल्विधिः इत्यत्र अल् इत्यनेन किं ग्राह्यं तदुच्यते। अल् च इह, अल् यद्यपि पूर्वमुक्तं किम्? अल् नाम अत्र वर्णपर्यायः इति पूर्वमुक्तं वर्तते। विगतपाठे अल् नाम वर्णपर्यायः इति स्पष्टता कृता वर्तते। परन्तु अल् विधिः इत्यनेन अल् इति कः ग्राह्यः तद् इतोपि स्पष्टता क्रियते। अल् च इह
स्थानीभूतः स्थान्यवयवश्च गृह्यते इति स्मर्तव्यम्। उभयत्रापि उदाहरणम् अग्रे चर्चयिष्यते। नाम यद्यपि उदाहरणानि चर्चितानि एव, तत्रापि इतोपि स्पष्टीकुर्वन् अग्रे इतोपि विचारः करिष्यते। अल् पुनः कथयामि। अल् नाम अत्र स्थानीभूतः ग्राह्यः। नाम यथा ई स्थाने य इति कृतः अस्माभिः सुधि उपास्यः इत्यत्र, तर्हि तत्र अल् इत्यनेन कः ग्राह्यः? अल्विधिः। नाम अल्विधेः विचारे क्रियमाणे तत्र अल्विधिः इत्यत्र अल् कः ग्राह्यः? स्थानीभूतः। नाम यः स्थानी भवति, वर्णपर्यायः, वर्णरूपः, सः अल् अत्र ग्राह्यः। अथवा स्थान्यवयवः, स्थानीयः वर्तते, तस्य अवयवः तत्र, अवयवः नाम तस्य कश्चन भागः अथवा तस्य किञ्चन अङ्गं तत्र ग्राह्यम्। एवं किल? स्थान्यवयवश्च गृह्यते अत्र। क्व अल्विधिः इति पदे अल् इत्यनेन स्थानी अथवा स्थान्यवयवः गृह्यते। समीचीनम्। अग्रे किं कथयति तत् पश्यामः। ततश्च आदेशस्य स्थानीभूतः यः अल्, स्थान्यवयवश्च यः अल्, तदाश्रयविधौ न स्थानीवदिति फलति। नाम एषः वस्तुतः सूत्रार्थः फलति। नाम किमपि नास्ति वस्तुतः, अत्र पार्थक्यं किमपि नास्ति। सूत्रार्थः यः अस्माभिः दृष्टः तस्य एव सरलतया इतोपि सुगमतया बोधं कारयन्नस्ति व्याख्याता। एवं किल? किमुक्तं? ततश्च आदेशभूतः, आदेशस्य स्थानीभूतः यः अल्, नाम आदेशः य, तस्य स्थानी कः? इ। अल् स्थान्यवयवश्च यः अल्, स्थान्यवयवः अल् कीदृशः भवति, कथं भवति इति तु ज्ञास्यते। एकम् उदाहरणं दास्यति अग्रे। स्थान्यवयवश्च यः अल्, नाम स्थानी कश्चन अस्ति, तस्य कश्चन यदि कोऽपि अवयवरूपः अल् वर्तते, तदाश्रयविधौ, नाम तम् आश्रित्य यः विधिः क्रियमाणः भवति, नाम स्थानीभूतम् अलम् आश्रित्य यः विधिः क्रियमाणः भवति, अथवा स्थान्यवयवभूतम् अलम् आश्रित्य यः विधिः क्रियमाणः भवति, तदाश्रयविधौ न स्थानिवत्, नाम तदाश्रयविधौ स्थानिवद्भावः न भवति इति फलति। इति एषः सूत्रार्थः फलितः भवति। समीचीनम्। तत्र अग्रे कथयति। तत्र स्थानीभूत अल्विधौ व्यूढोरस्केन इति उदाहृतमेव। तत्र स्थानीभूतः यः अल्, तदाश्रयविधौ स्थानिवद्भावः न भवति इत्यस्य उदाहरणं व्यूढोरस्केन इति उदाहृतमेव अस्माभिः। यतः तत्र स्थानी कः? विसर्गः। आदेशः कः? स इति सत्वं, नाम विसर्जनीयस्य सः इत्यनेन कृतं सत्वम् अथवा सकारः आदेशः भवति। एवं किल? अतः तत्र कथयति, तत्र स्थानीभूत अल्विधौ, स्थानीभूताल्विधौ, अर्थात् स्थानीभूतः यः अल्, तदाश्रित्य यः विधिः क्रियमाणः भवति, तद्विधौ स्थानीवद्भावः न भवति इति एतस्य उदाहरणं तु व्यूढोरस्केन इति उदाहृतमेव इति कथयति। समीचीनं। तदनन्तरं अग्रे किं कथयति? यथा वा, नाम स्थानीभूतः यः अल्, तदाश्रित्य अथवा तमाश्रित्य यः विधिः क्रियते, तत्र स्थानीवद्भावः न भवति इति इत्यस्य एकम् उदाहरणं तु दत्तं। किं? व्यूढोरस्केन। अग्रे कथयति यथा वा, अर्थात् अथवा एवमपि उदाहरणम् अस्ति। यथा नाम अन्यत् किमपि उदाहरणमत्र इदानीं
तत्र आरभमाणः वर्तते ग्रन्थकारः, नाम अन्यस्य उदाहरणस्य आरम्भं कुर्वन् अस्ति व्याख्याता। विचारः स एव। कः विचारः? यत् अल्विधौ स्थानिवद्भावः न भवति। तत्रापि यः द्विधः सूत्रार्थः अधुना अस्माभिः, नाम अल्विधि इत्यत्र अल् इत्यनेन यः तत्र पक्षद्वयं ग्राह्यम् इति यद् अस्माभिः अधुनैव श्रुतं, किम् आदेशः, नाम नाम तत् अल् इत्यनेन स्थानीभूतः गृह्यते, अपि च स्थान्यवयवश्च गृह्यते। नाम आदेशस्य स्थानीभूतः यः अल्, स्थान्यवयवश्च यः अल्, तदाश्रयविधौ स्थानिवद्भावः न भवति इति यः अस्माभिः निषेधपक्षे यः सूत्रार्थः अधुना श्रुतः, तत्र आदेशस्य स्थानीभूतः यः अल्, तदाश्रयविधौ स्थानिवद्भावः न भवति इति एतस्य एकम् उदाहरणं दृष्टं व्यूढोरस्कः। द्वितीयम् उदाहरणम् अधुना अग्रे वक्ष्यति। यथा वा इत्यतः आरभ्य तद्विषये चर्चा करिष्यते। तत्तु शृणुमः एव। पुनः ततः पश्चात् वयम् अल्विधि इत्यत्र अल् इत्यनेन अपरः अर्थः यः ग्राह्यः कः? स्थान्यवयवश्च यः अल्, तदाश्रयविधौ स्थानिवद्भावः न भवति, तद्विषये पश्चात् चर्चा भविष्यति। एवं किल? तद्विषये चर्चा पश्चात् भविष्यति। अधुना तु तावत् वयं स्थानीभूतः यः अल्, तदाश्रयविधौ स्थानिवद्भावः न भवति इत्यस्य यथा व्यूढोरस्केन इति उदाहरणं दृष्टं, तद्वत् अन्यत् एकम् उदाहरणम् अग्रे पश्यन्तः स्मः। यथा वा इत्यतः आरभ्य किं तत्र कथयति इति चेत्, धिवि प्रीणने इति कश्चन धातुः भ्वादिगणस्थः। तत्र धिनोति धिनुतः धिन्वन्ति एवं रीत्या रूपाणि भवन्ति। यद्यपि रूपाणि श्रुत्वा ज्ञायते, एवं भाति यत् कदाचित् एषः धातुः स्वादिगणस्थः स्यात्। यथा तत्र सुनोति सुनुतः सुन्वन्ति एवं रूपाणि भवन्ति, परन्तु एषः धातुः भ्वादिगणस्थः एव वर्तते। विशेषः तत्र अस्ति कश्चन, ज्ञास्यते, रूपसिद्धिं कृत्वा वयं ज्ञास्यामः। मित्राणि, किमर्थं वयं यथा वा इत्यतः विचारम् आरभमाणाः स्मः? सः पक्षः मया उपस्थापितः एव, व्याख्यात्रा उक्तमेव वर्तते। परन्तु इदानीं यथा वा इत्यतः अग्रे यः विचारः यः वर्तते, सः विचारः इति अस्माभिः ज्ञायते। तत्रापि व्यूढोरस्केन इत्यत्र यथा विचारः प्रवृत्तः, तद्वत् अत्रापि तथैव अत्रापि विचारः प्रवर्त्स्यति यथा वा इत्यतः अग्रे। परन्तु अग्रिमस्य विचारस्य करणात् पूर्वम् अहं भवतां सरलतायाः दृष्ट्या तत्र अपेक्षितं यत् क्रियापदं, नाम एतं विचारमादाय यत् क्रियापदम् अपेक्षितं, तस्य क्रियापदस्य रूपसिद्धिम् आदौ भवतां सविधे वक्तुम् इच्छामि। भवन्तः यदि तत् पुरतः लिखन्ति, नितान्तं स्पष्टतया अग्रिमः विचारः स्पष्टः भविष्यति। यदि बुद्धौ स्थापयितुं शक्नुवन्ति तर्हि अपि क्लेशो नास्ति। अस्माभिः यत् क्रियापदमादाय अग्रिमः विचारः कर्तव्यः वर्तते। विचारः कः? यत् स्थानीभूतः यः अल्, तदाश्रयविधौ स्थानिवद्भावः न भवति इति। तदर्थं क्रियापदं स्वीकर्तव्यं धिन्वन्ति इति। धिनोति धिनुतः धिन्वन्ति। तत्र धिवि प्रीणने इति धातोः बहुवचनान्तं क्रियापदमिदं भवति। समीचीनं। तत्र धिन्वन्ति इत्यस्य रूपस्य सिद्धिं कृत्वैव वयं यथा वा इत्यतः अग्रे सिद्धान्ते प्रवेशं करिष्यामः। यथा मया पूर्वं वारं वारम् उच्यते एव यत् प्रक्रियां विना सिद्धान्तः गृहीतुं न शक्यते। अतः
प्रक्रिया आदौ अस्माकं स्पष्टा सुदृढा च स्यात्। एवं किल? अतः धिन्वन्ति इत्यस्य प्रयोगस्य सिद्धिः कर्तव्या। अधुना कः धातुः? धिवि प्रीणने। सः कीदृशः धातुः? इदित् धातुः। कीदृशः? इदित्। इदितो नुम् धातोः इत्यनेन सूत्रेण यः धातुः इदित् भवति, इदित् नाम इत् इत् यस्य सः, नाम इत् अर्थात् इकारः, इकारः इत् यस्य सः इदित्, इत् इत् यस्य सः सः इदित्, तत्र प्रथमः इत् अर्थात् इकारः। धिवि इत्यत्र वकारात् परः यः इकारः सः इत् संज्ञकः। उपदेशे जनुनासिक इति इत्यनेन इत् संज्ञा भवति, तस्य लोपः च भवति। किमवशिष्यते? धिब्। समीचीनं। तर्हि तत्र सूत्रकारेण उच्यते इदितो नुम् धातोः, नाम यः धातुः इदित् वर्तते तस्य नुमागमः भवतु इति। तर्हि धिव् इति धातुः वर्तते, तस्य नुमागमः वक्तव्यः। नुमः किम् अवशिष्यते? न व्यञ्जनरूपं न वर्णं वयं प्राप्नुमः। कस्मात्? नुमः सकाशात्। नुम् इत्यत्र मकारस्य इत् संज्ञा भवति, उकारः तत्र उच्चारणार्थः न इति अवशिष्यते। नुम् मित् अस्ति, अतः वयं जानीमः, अस्माभिः मिदचोन्त्यात् परः इति परिभाषा पठिता एव अस्ति। धिवि इत्यत्र यः अन्त्यः अच वर्तते इकारः, तस्मात् परतः आगत्य नुम् तिष्ठति। एवं किल? अतः स्थितिः भवति धी न व। तर्हि धातुः कः सिद्धः भवति अत्र अधुना? नुम् सहितः धातुः धिन्व। धिन्व इति रूपम् इति धातुः सिद्धः भवति। समीचीनं। धिन्व इत्यवस्थायां धिन्व इति धातोः बहुवचने कः प्रत्ययः भवति? झि प्रत्ययः। समीचीनम्। अत्र धिन्व झि इत्यवस्थायाम् एकं सूत्रं धिन्वी क्रीण्व्यो रच, तत् सूत्रम् अग्रे पठिष्यते। सद्यः अग्रिमं कार्यं येन सूत्रेण क्रियमाणं वर्तते इति कृत्वा तत्सूत्रोल्लेखः अत्र क्रियते, तावदेव। धिन्वी क्रीण्व्यो रच इत्यनेन सूत्रेण धिन्व झि इत्यवस्थायां धिन्व इत्यत्र वर्तते यः वकारः, तस्य वकारस्य उ इति आदेशः क्रियते। कः आदेशः क्रियते? उ इति क्षन्तव्यः। वकारः तु नास्ति एव, उकारः अस्ति। नैव नैव नैव, अहमेव भ्रान्तः। वकारः एव अस्ति। अतः मूलधातुः तु कः वर्तते? धिव् इति, धिवि इति। तस्य किमवशिष्टं? धिव् इति। तस्य च नुमागमः खलु कृतः? सत्यं। तर्हि कः धातुः लब्धः? धिन्व, वकारान्तः धातुः एषः। ततः कः प्रत्ययः कृतः? झि। धिन्वी कृण्व्यो रच इत्यनेन किं कर्तव्यमिति चेत् वकारस्य स्थाने उ इति क्रियते। एवं खलु? का स्थितिः जायते? धिन् उ अन्ति इति स्थितिः जायते। स्थानी कः? वकारः। आदेशः कः? उकारः। उ इति आदेशः कस्य स्थाने कृतः? वकारस्य स्थाने कृतः। का स्थितिः लब्धः? धिन् उ अन्ति, क्षन्तव्यः, धिन् उ झि इति स्थितिः लब्धा। मेलनेन धिनु झि इति स्थितिः लब्धा। धिनु झि इत्यवस्थायां तत्र झ इत्यस्य स्थाने अन्तादेशः, झोन्तः इत्यनेन सूत्रेण अन्तादेशः भवति। परन्तु झि इत्यत्र यद् व्यञ्जनरूपं वर्तते झ इति, तस्य स्थाने एव अन्तादेशः भवति इति स्मरन्तु। झि इत्यस्य इकारस्तु तथैव तिष्ठति। एवं खलु?
अतः अन्त् अन्तादेशः अपि तत्र यः अन्तादेशः यः वर्तते सः तकारान्तः वर्तते सः आदेशः। अतः अन्त् इति आदेशः भवति, इकारः तस्मिन् सम्मिलितः भवति, अन्ति इति लभ्यते। अतः का स्थितिः लब्धा अधुना? धिनु अन्ति। धिनु अन्ति इत्यवस्थायां तत्र धिनु इत्यत्र यः उकारः तस्य स्थाने इको यणचि इत्यनेन वकारः आगच्छति, उ स्थाने व आगच्छति। एवं खलु? धिन् धिन् व अन्ति मेलनेन किं जायते? धिन्वन्ति इति रूपं सिद्धं भवति। अत्र भवतां बुद्धौ जिज्ञासा जाता स्यात्, भोः यदि अत्र वकारः एव अपेक्षितः तर्हि धिन्वि कृण्व्यो रच इत्यनेन सूत्रेण आदौ एव विद्यमानस्य वकारस्य स्थाने उकारः किमर्थः? धातौ विद्यमानस्य वकारस्य स्थाने उकारः, तदनन्तरं तस्य स्थाने पुनः इको यणचि इत्यनेन वकारः, तदनन्तरं पुनः धिन्वन्ति इति रूपसिद्धिः। किमर्थम् एतद् गुरुभूतं कार्यं सर्वम् इति चेत् तादृशी शङ्का यदि जाता तर्हि सा शङ्का स्वाभाविकी एव। अत्र उत्वम् अपेक्षितमेव, साक्षात् अत्र तस्य तथा प्रयोजनं नावगम्येत, परन्तु एकवचने द्विवचने वा उत्वम् अपेक्षितम्। एकवचने किं रूपं वर्तते? धिनोति। अतः एव मया पूर्वं प्रथमपुरुषस्य सर्वाणि रूपाणि उक्तानि। धिनोति, धिनुतः, धिन्वन्ति। तत्र धिन्वति प्रत्ययः तत्र वकारस्य स्थाने उकारः भवति। धिनुति धिनुति इत्यवस्थायां सार्वधातुकार्धधातुकयोः इत्यनेन उकारस्य गुणः भवति। धिनोति इति रूपं भवति। द्विवचने तु गुणः न भवति, अतः उकारः तथैव तिष्ठति, धिनुतः। अतः तत्र अस्य उकारस्य अपेक्षा वर्तते। प्रथमवचनार्थं द्विवचनार्थं च विहितः एषः उकारः बहुवचने अपि प्राप्यते। अतः प्रक्रियानुरोधेन अत्र आदौ वकारस्य उत्वं विधीयते, तदनन्तरं तस्य इको यणचि इत्यनेन यणत्वात् पुनः वकारः एव अस्माभिः प्राप्यते, धिन्वन्ति इति रूपं सिद्ध्यति इत्यर्थः। समीचीनं। भ्वादिगणस्थः एषः धातुः, अतः शप् किमर्थं न जातः इति शङ्का यदि अस्ति तर्हि शपि कर्तव्ये एव अत्र वस्तुतः उ इति आदेशः क्रियते। नाम सद्यः लाघवेन इति चिन्तयन्तु भवन्तः। शपं प्रबाध्य एव अत्र धातोः उ इति यः आदेशः क्रियते सः अत्र शपः अपवादरूपेण वकारस्य च आदेशरूपेण अपि आयाति, अपवादत्वेनापि आयाति, किञ्च विकरणत्वेनापि अत्र तिष्ठति इति भवन्तः चिन्तयन्तु। भ्वादिगणस्था काचित् विशिष्टा विलक्षणा च एषा व्यवस्था वर्तते, याञ्च व्यवस्थां वयं भ्वादिप्रकरणे एव द्रक्ष्यामः। सद्यः तु अस्माकम् अत्र अन्यः एव विचारः वर्तते। अस्तु, एवञ्च एतावता अस्माभिः तत्र धिन्वन्ति इति प्रयोगः साधितः। आरम्भात् आन्तं यावत् धातोः स्वीकारात् अन्तादेश धिन्वन्ति इति प्रयोगस्य सिद्धिं यावत् सर्वापि रूपसिद्धिः अस्माकं पुरतः अथवा बुद्धौ अस्ति इति अहं विश्वसिमि। पुरतः अथवा बुद्धौ अस्ति तर्हि एव अस्माभिः इदानीम् अग्रिमा या पङ्क्तिः अस्ति सिद्धान्तपरा तस्याः समन्वयनं करिष्यते। आगच्छन्तु इदानीं। वयम् अग्रिमा पङ्क्तिः किमर्थं पश्यन्तः स्मः इति चेत् तत्र उक्तं यत् अल् शब्देन अत्र स्थानीभूतः अल् ग्राह्यः, तदाश्रयविधौ स्थानिवद्भावः न भवति इति एतादृशस्य निषेधस्य अर्थस्य एकं तु उदाहरणं दृष्टं व्यूढोरस्केन, अपरम् उदाहरणं धिन्वन्ति इति। पश्यन्तु पङ्क्तौ किमुक्तं। धिवि प्रीणने इति धातोः
लटि आदौ लट्लकारः भवति। पुरुषस्य झेः अन्तादेशे नाम झेः स्थाने अन्तादेशः आदौ क्रियमाणः अस्ति अनेन। यद्यपि अस्माभिः तद् उत्वादिकं कृत्वा अन्तादेशः कृतः, पूर्वमपि कर्तुं शक्यते अथवा कदाचित् प्रक्रियानुरोधेन पूर्वमेव कर्तव्यः स्यात्। अस्तु, पूर्वमेव अवगच्छन्तु। अन्तादेशे धिन्वी कृण्व्यो रच इति विकरणस्य उकारस्य यणिवकारे सति, एवं खलु? अत्र प्रक्रियायाम् ईषदिव परिष्कारः कर्तव्यः। तत्र धिन्व इत्यस्मात् इत्यत्र ऊ स्थाने नाम व स्थाने उ इति उक्तं खलु मया? न, तथा न। अत्र धिन्व इत्यस्य वकारस्य अकारादेशः भवति। अहं किञ्चित् नाम यदा मया अग्रिमा पङ्क्तिः पठिता तदा किञ्चित् स्मृता। धिन्वीर्ण्व्योक्रच इत्यत्र स्था प्रक्रिया, तच्च सूत्रं। तस्य सूत्रस्य तेन सूत्रेण कार्यद्वयं क्रियते। किं क्रियते? धिन्व इति धातोः अकारान्तादेशः नाम अन्त्यस्य अकारादेशः क्रियते। उ इति प्रत्ययः तत्र पृथक्तया विकरणेन भवति, विकरणप्रत्ययः भवति। अतः सकृत् एकवारं पुनः चिन्तयन्तु। धिन्व एतावत्पर्यन्तं सिद्धं खलु? तदनन्तरं झि प्रत्ययः, अन्तादेशः, धिन्व अन्ति, समीचीनम्। इदानीं कार्यद्वयं। धिन्व इत्यत्र वकारस्य अकारः, उ इति च प्रत्ययः, एतत् कार्यद्वयं भविष्यति। तर्हि का स्थितिः जाता? धिन् आ अर्थात् धिना उ अन्ति इति स्थितिः अधुना लब्धा। धिना उ अन्ति इति स्थितौ अधुना अत्र सूत्रं प्रवर्तते अतो लोपः। तेन यः अकारान्तादेशः कृतः वकारस्य तस्य लोपः भवति। किम् अवशिष्यते? धिन् उ अन्ति नाम लभ्यते ततः परमपि धिनु अन्ति इत्येव। परन्तु अत्र नाम उ यः वर्तते सः वकारस्य स्थाने न आगतः अस्ति इति मया यत् पूर्वमुक्तं तत्र किञ्चित् परिष्कारं कुर्वन्तु। सः उ वकारस्य स्थाने न आगतः, वकारस्य स्थाने तु अकारः आगच्छति। उ इति पृथक्तया शपं प्रबाध्य तत्र कश्चन विकरणप्रत्ययः विधीयते। समीचीनं। तस्य च संज्ञा आर्धधातुकसंज्ञा भवति। आर्धधातुकसंज्ञकः सः भवति। शप्तु सार्वधातुकसंज्ञकः भवति, तिङ्क्षित् सार्वधातुकं। परन्तु एषः उ इति यः विधीयते तस्य आर्धधातुकसंज्ञा भवति। उ इति विकरणप्रत्ययः यः विधीयते। समीचीनम्। अतः धिन्व वकारस्य स्थाने अकारः, धिना उ अन्ति इत्यवस्थायां तदेव अतोलोपः इत्यनेन मया अकारस्य लोपः उक्तः। धिन् उ अन्ति, धिनु अन्ति इत्यवस्थायां तत्र उकारस्य स्थाने इको यणचि इत्यनेन यणं भवति इत्यत्रैव अस्माकं विचारः अपि अस्ति अग्रे। आम्, तर्हि यण उकारस्य स्थाने कः वर्णः आगच्छति? वकारः आगच्छति। अतः धिन्व अन्ति मेलनेन धिन्वन्ति इति रूपं सिद्ध्यति। अस्तु, धिन्वन्ति इत्यस्य प्रयोगस्य सिद्धिः जाता। अधुना अस्माभिः अत्र नाम अल्विधौ स्थानिवद्भावः न भवति। तत्रापि स्थानीभूतः यः अल् तदाश्रयविधौ स्थानिवद्भावः न भवति इति अल् द्वारा प्रथमः यः अर्थः गृह्यते इति यः विचारः आरब्धः आसीत्, तद्विचारसम्बद्धः विचारः अथवा तद्विचारसम्बद्धा स्पष्टता इदानीम् अग्रे क्रियते। किमुच्यते? पश्यन्तु। यथा वा धिवि प्रीणने इति धातोः लटि लट् प्रत्ययः क्रियते प्रथमपुरुषस्य झेरन्तादेशे, नाम प्रथमपुरुषस्य झि प्रत्ययः तस्य अन्तादेशे धिन्वी कृण्व्यो रच इति विकरणस्य उकारस्य, नाम अत्र उकारः इति विकरणप्रत्ययः वर्तते, मध्ये यः आगच्छति। ततः पूर्वं धातोः वकारस्य स्थाने तु अकारः अस्माभिः कृतः एतेनैव सूत्रेण। यदि भवन्तः एतस्य सूत्रार्थम् एकवारं पश्यन्ति ज्ञास्यते, यद्यपि अग्रे पठिष्यते विस्तरेण इति उक्तमेव। अतः एतेनैव सूत्रेण तत्र वकारस्य उकारः विकरणप्रत्ययश्च इति कार्यद्वयं क्रियते। समीचीनम्। अस्तु, समग्रं रूपम् अस्माभिः निर्मितमेव। तत्र कथयति
धिन्वि कृण्वयो रच इति विकरणस्य उकारस्य यणिवकारे सति नाम धिनु अन्ति इत्यवस्थायाम् उ इति इक् अस्ति, तस्य स्थाने वकारः क्रियते खलु। अत्र का स्थितिः लभ्यते? धिन्व अन्ति, धिन्वन्ति इति रूपं साधितं खलु। तर्हि यण यत्र कृतः तत्र अस्माकं विचारः वर्तते। अत्र इदमेकं स्मरन्तु, उ इति यद् विकरणप्रत्ययः कृतः खलु, तस्य का संज्ञा? आर्धधातुकसंज्ञा। केन? आर्धधातुकं शेषः इत्यनेन। सार्वधातुकसंज्ञकः सः नास्ति, यतः शपं प्रबाध्य अथवा शप् विषये सः प्रवृत्तः वर्तते, तत् अग्रे पठिष्यते। यतः भुवादिगणे विकरणप्रत्ययः वस्तुतः शप् भवति, परन्तु तस्य अपवादः एषः। शप् विषये अत्र शप् न भवति, परन्तु उ इति भवति विकरणप्रत्ययः अत्र एतेभ्यः एव धातुभ्यः। अतः एषः आर्धधातुकसंज्ञकः भवति। कुतः? एषः शित् नास्ति, न च एषः तत्र पित् अपि अस्ति, तिङ् अपि नास्ति, शिदपि नास्ति। अतः आर्धधातुकसंज्ञा अस्य वर्तते आर्धधातुकं शेषः इत्यनेन। समीचीनम्। अतः किं कथयति? विकरणस्य उकारस्य यणिवकारे सति, नाम वकारः यण कृतः, तस्य स्थानिवद्भावेन, तस्य स्थानिवद्भावः प्राप्तः खलु, आदेशः स्थानिवत् स्यात्। नाम एषः इदानीं यः व यण वर्तते सः किंवत् स्यात्? ऊवत् स्यात्। उ इत्यस्य का संज्ञा वर्तते? विकरणस्य आर्धधातुकसंज्ञा वर्तते इति उक्तमेव। स्थानिवद्भावेन आर्धधातुकत्वात्, नाम उ इति आर्धधातुकसंज्ञकः वर्तते, अतः सः स्थानिवद्भावेन इदानीं नाम आर्धधातुकसंज्ञकः सः, तस्य आर्धधातुकधर्मः इदानीम् अस्मिन् वकारे अपि भवति खलु, यः यणादेशः कृतः इको यणचि इत्यनेन। अतः इदानीम् अस्य वकारस्यापि आर्धधातुकत्वं स्यात्, एवं खलु। आर्धधातुकत्वात् स्वतः वलादित्वाच्च, न वा? एषः वलादिः अपि वर्तते, आर्धधातुकसंज्ञकः अपि अधुना सम्पन्नः। कः? व इति आदेशः। वलादिः नाम वकारः वल् प्रत्याहारे अन्तर्भवति खलु। अतः व्यपदेशिवद्भावेन सः स्वस्य एव आद्यः वर्तते, आदिमः वर्तते। स एव आद्यः, स एव मध्यमः, स एव अन्त्यः। व्यपदेशिवद्भावेन सामान्येन पूर्वं चर्चा, व्यपदेशिवद्भावस्य सामान्येन पूर्वं चर्चा अपि अस्माभिः कृता एव वर्तते। नाम यत्र एकः एव भवति, सः एव आद्यः, स एव मध्यमः, स एव अन्त्यः चिन्त्यते प्रक्रियायाः निर्वाहाय। अतः स्वतः नाम स्वयमेव सः वकारः वलादिरपि वर्तते। वलादि तु सः अस्ति एव, कुतः? वल् प्रत्याहारे अन्तर्भवति। पुनः स्थानिवद्भावेन तस्मिन् आर्धधातुकत्वमपि आयातम्, एवं किल। एतद्विषयद्वयं, किं विषयद्वयं? वलादित्वम् आर्धधातुकत्वं च कस्य कृते अपेक्षितं भवति? आर्धधातुकस्येड् वलादेः इत्यस्य सूत्रस्य कृते अपेक्षितं भवति। तर्हि आर्धधातुकस्येड् वलादेः इत्यनेन अत्र व इत्यस्य इडागमः स्यात्। आर्धधातुकत्वं स्थानिवद्भावेन लब्धम्, उ इति आर्धधातुकसंज्ञकः आसीत्, अतः वलादिः एषः स्वयमेव वर्तते, अतः इडागमः अत्र स्यात्। इडागमः यदि अत्र स्यात् तर्हि का स्थितिः स्यात्? धिन् इ उ, क्षन्तव्यः, व इति आदेशः कृतः अस्ति खलु, व धिन् इ व अन्ति। तर्हि तत्र धिन्वि अन्ति इत्यवस्थायां पुनः यण, धिन्व्य अन्ति, धिन्व्यन्ति इति अनिष्टः प्रयोगः स्यात्। सः तु नापेक्षितः। नैव, तथा न स्यात् खलु अनिष्टः प्रयोगः। पुनः पश्यन्तु, विलिख्य पश्यामः। धिनु वकारस्य इडागमः, स च आद्यन्तौटकितौ इत्यनेन तस्य आद्यवयवः, एवं खलु। धिनु इ व अन्ति, सम्यक् सम्यक्। वकारात् परः न तिष्ठेत् कः? इकारः, इडागमः, तस्मात् पूर्वं तिष्ठेत्, टित्वात् आद्यन्तौटकितौ इति नियमात्। तर्हि धिनु इ वन्ति, धिनु इ अनयोः यण स्यात् पुनः। तर्हि उकारस्य स्थाने वकारः, धिन्व इ, धिन्वि, एवं खलु। उकारस्य वकारः जातः, धिन्विवन्ति, अधुना सम्यक् जातं। धिन्विवन्ति इति अनिष्टः प्रयोगः स्यात्, न वा? धिन्विवन्ति इति अनिष्टः प्रयोगः यथा न स्यात्, अत्र इडागमः एव न स्यात्,
तर्हि इडागमः यथा न स्यात् तदर्थं किम् अपेक्षितं? यः वकारः अत्र लब्धः उ स्थाने व, तस्य आर्धधातुकत्वं न स्यात्। आर्धधातुकत्वं तस्य कदा न भविष्यति? यदि उ इति स्थानिनः आर्धधातुकधर्मः अस्मिन् अतिदिष्टः न भविष्यति, तदा अस्य आर्धधातुकत्वं न भविष्यति। उ इति स्थानिधर्मः, व इति आदेशः। स्थानिधर्मः कः? आर्धधातुकधर्मः। सः आर्धधातुकधर्मः वकारे यथा न प्रविशेत् ततः तदर्थं किं वक्तव्यम्? अनल्विधौ इति निषेधः वक्तव्यः। अल् विधिः अत्र वर्तते, नाम तदेव स्थानीभूतः यः अल् तदाश्रयविधौ कर्तव्ये स्थानिवद्भावः न भवति इत्यर्थः। अतः अत्र इडागमः अपि न भवति इति। अग्रे कथयति, वकारस्य स्थानीभूतः यः अल् उकारः तदादेशं वकारम् आर्धधातुकत्वेन आश्रित्य प्रवर्तमानस्य इटः स्थान्यलाश्रयत्वात्। अस्याः पङ्क्तेः अभिप्रायः स एव अस्ति, परन्तु अग्रिमपाठे अस्याः पङ्क्तेः सरलतया इतोपि अभिप्रायम् अहं बोधयिष्यामि। यद्यपि विचारः अत्रत्यः समाप्तः एव अस्ति, परन्तु इतः आरभ्य कुतः? वकारस्य स्थानिनः यः अल् उकारः, इतः आरभ्य समन्वयनम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठस्य अत्रैव उपसंहारः क्रियते। अतः आरब्धं विचारम् एकवारं वयं पुनः सूक्ष्मतया चिन्तयामः। अग्रिमे पाठे च करिष्यमाणानां विचाराणां तत्र सरलतया अवगमनाय सिद्धाः स्याम। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च षष्ठः पाठः अच्सन्धिप्रकरणस्य अत्र सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।